్రబ్యేక్ష్మీర్మశ్ వృణేత వృక్షోదాయా భగవద్ శ్రీవారాహీ దై నమీద్రోదస్నానం సమర్పయామీ దై నమోదస్నాం సమర్పయామీ सर्वरूपे सर्वेशे समन्विते सर्व भयेभ्यस्त्राहि नो देवि वाराहि देवि तां ममावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हृण्ं विन्देयं गामश्वं पुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनाथप्रबोदिनीं श्रियं देवि पहे श्रीर्मां देवीं सुताम् कांसो अस्मितामिरण्यप्राकारामार्द्राञ्ज्वलन्तें धृप्तां तर्पयन्तीं पद्मे सितां पद्मवरणां तामिहो पये श्रियं चन्द्रां प्रभासां शशाज्ज्वलन्तीं श्रियं लोके देवजुष्ठामुदारां तां पद्मिनीमीं शरणमः अग्नियत्र महादेवे जय वित्मः कृष्णपत्नी जये लक्ष्मी प्रचोधया तु सक्तुमि वतिद उनापरन्दो यत्र देरा मनसा वाचा मक्रदा अत्रासका सक्षानि जानते पद्रेशा आन लक्ष्मी निहदादिवाजे प्रणोदेवे सरस्वतीवाजे विर्वाजने एवते धीनाम वित्रेयवतो गौरीर्ममया सलीलान दक्षतेगवति पदेशा चतुष्पदि अष्टा आवदेन पदि भववशे सहस्रा अक्षरा परमेव्योमन्न या देवी सर्वभूतेषु विष्णुमायेति शब्दता नमस्तस्यै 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 ते नमो नमः भगवत्यै नमः

वाराहिदेन नुम दुर्गां नुम सृजान्धयायेन नमो नमः विद्यमङ्गलमहाीराजनदीपं समर्पयामि रच्चाहं धारयामि जगदम्बष्पपालिनी माता